ॐ शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। शिव अष्टोत्तरम्। ॐ शिवाय नमः। ॐ महेश्वराय नमः। ॐ शाम्भवे नमः। ॐ पिनाकिने नमः। शिष्यकराय नमः। ॐ वामदेवाय नमः। ॐ विरूपाक्षाय नमः। ॐ कपर्दिने नमः। ॐ नीलहलाय नमः। ॐ शङ्कराय नमः। ॐ शूलपाण्डे नमः। ॐ खट्वाङ्गिने नमः। ॐ विष्णुवल्लभाय नमः। ॐ श्रीविष्टकाय नमः। ॐ अम्बिकानाथाय नमः। श्रीकण्ठाय नमः। भक्तवत्सलाय नमः। भवाय नमः। ॐ शर्वाय नमः। ॐ दृढकेशाय नमः। ॐ शितिकण्ठाय नमः। ॐ शुभप्रियाय नमः। उग्राय एवं कपालिने नमः। ॐ कमलाय नमः। ॐ अन्धकासुरदाय नमः। ॐ गङ्गाधराय नमः। नड्वाङ्गे नमः। कालकालाय नमः। कृतज्ञे नमः। ॐ भीमाय नमः। ॐ परशुहस्ताय नमः। ॐ मृदुग्बणने नमः। ॐ जटाधराय नमः। कैलासवासिने नमः। ॐ कशिविदे नमः। ॐ कडालाय नमः। ॐ त्रिपुरान्तकाय नमः। प्रशाङ्ग्याय नमः। ॐ वृषभारूढाय नमः। ॐ भस्मतुलाय नमः। ॐ विग्रहाय नमः। ॐ समप्रियाय नमः। ॐ शर्वमयाय नमः। ॐ त्रयमूर्तिन्ये नमः। ॐ अनीश्वराय नमः। ॐ सर्वज्ञानाय नमः। ॐ परमात्मे नमः। ॐ सर्वमूर्तिङ्गतश्लेलोचनाय नमः। ॐ विष्णे नमः। ॐ यज्ञमायाय नमः। ॐ श्यामाय नमः। ॐ प्रजङ्घ्राय नमः। ॐ सदाशिवाय नमः। ॐ विघ्नेश्वराय नमः। ॐ प्रभाज्ञाय नमः। ॐ गणनायकाय नमः। ॐ प्रवज्राय नमः। ॐ हिरण्यग्रहराय नमः। ॐ सुतृप्त्याय नमः। ॐ गिरीशाय नमः। ॐ गिरिशयाय नमः। ॐ अनायकाय नमः। ॐ पूजनभूषणाय नमः। ॐ प्रकर्याय नमः। ॐ गिरिधन्वे नमः। ॐ गिरिप्रियाय नमः। ॐ कृतवासाय नमः। ॐ पुरात्ने नमः। महादेवाय नमः। पुरात्याय नमः। मृत्युञ्जयाय नमः। सर्वात्मने नमः। जगत्प्रियाय नमः। जगद्गुरुवे नमः। ॐ महेशाय नमः। ॐ महास्तदजनपदाय नमः। ॐ शार्विग्रहाय नमः। ॐ रुद्राय नमः। ॐ भूतभूताय नमः। ॐ सरण्ये नमः। ॐ हरिप्रज्ञाय नमः। ॐ दिगम्बराय नमः। ॐ अष्टमूर्त्यै नमः। ॐ अनेकात्माय नमः। ॐ सिद्ध्याय स्वाहा नमः। शुद्धविग्रहाय नमः। ईश्वराय नमः। कण्ठपरक्षिणे नमः। ॐ अजाय नमः। ॐ पापविमोचनाय नमः। ॐ हृदयाय नमः। ॐ पाशुपताय नमः। ॐ देवाय नमः। ॐ महादेवाय नमः। ॐ अव्याय नमः। ॐ हरे नमः। ॐ बुधिज्ञाय नमः। ॐ अव्यक्राय नमः। ॐ भगवत्यप्रदाय नमः। ॐ तर्षविणे नमः। ॐ हराय नमः। ॐ अव्यकृताय नमः। ॐ शरस्त्रशाय नमः। ॐ शर्कर्ते नमः। ॐ अवर्कृताय नमः। ॐ आनन्दाय नमः। ॐ तारकाय नमः। ॐ परमेश्वराय नमः। ॐ श्री परमेश्वरमूर्ति नानाविधान श्री अष्टोत्तरशतनामावलि अर्चनां समर्पयामि।